ॐ रं ह्रीं ह्रूं ह्रीं ह्रौः सप्ताश्वरथमारूढं प्रचण्डं काश्यपात्मजम् श्वेतपद्मधरं देवं तं सूर्यं प्रणम्यहम्। अहं भास्करमाश्रयामि मह्यम् सर्वज्ञमादित्यम् अचिन्त्यरूपम् सर्वप्रकाशं जगतां विभासं सर्वादिनाशं प्रणमामि सूर्यम्। सप्तार्चिषं सप्तमुखं सदा वै लोकत्रयं भावयितुं विराजन् तेजस्वरूपं ज्वलनं सुवर्णं तं भास्करं विश्वपते नमामि। त्वं हि सृष्ट्या च पालनाय च नित्यं संसारयन्त्रं परिगृह्य धत्ते कालस्वरूपं विधिशास्त्रवेद्यं लोकत्रयेकमधिष्ठितं त्वं च योगः त्वं च यज्ञः त्वमपि ज्ञानमुत्तमम् त्वं हि सर्वं स्वाधिष्ठानं त्वत्तो भूता भवन्ति च। हिरण्मयः स्वर्णतनुर्बलाढ्यः महातपः सर्वमयोद्भुतात्मा माहेश्वरो वैष्णवचक्रगामी रुद्रस्य रूपं भजते विभाति। सत्ये हि धर्मध्वजमण्डितो भूत् त्रेतायुगे मान्धातृवंशराजः द्वापरयुगेष्वंशजातकुत्स्थः कलौ तु मार्ताण्डतनुं भजामि। ॐ सूर्याय नमः भानवे नमः खगाय नमः आदित्याय नमः दिवाकराय नमः मार्ताण्डाय नमः भास्कराय नमः रवाय नमः मित्राय नमः पुष्णे नमः विष्णवे नमः महाबलाय नमः तेजसे नमः जयाय नमः ग्रहेशाय नमः। यं स्मरेत् सूर्यमार्ताण्डं भक्तियुक्तः सदाशयः सर्वव्याधिविनिर्मुक्तः सर्वकामफलाप्नुयात् सर्वदुःखं हरत्याशु सर्वसम्पत्तिदायकः राज्यमारोग्यमायुष्यं धनधान्यं प्रदास्यति। राज्यं धनं सन्तानं च सर्वान् कामान् लभेन् नरः शत्रुन् हन्यात् स्मृतिमात्रेण धर्ममोक्षं च लभ्यते इति सर्ववेदसार आदित्यस्तोत्रं सम्पूर्णम्।